दरिद्रन्नीललोहित येषां पुरुषाणामेषां मयूनां माभेर्मा रोमो येषां किञ्चनाममतो या ते रुद्रशिवा ततो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे इवागं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रपरामहे मतिम् वदद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृतिक्षेद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुराय्ये पिता तदस्यामतौ रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानवुक्षन्तमुदमानवुक्षितम् मानो वधेः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषुमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीरहविष्पन्तो नमसा विधेमते आरात्ते गोघ्नौ तपूरुषज्ञे क्षेद्वीराय सुम्नमस्मेते अस्तु अधिदेव ब्रूह्यता जनः सम्मैच्छद्विवर्हाः स्तुहि श्रुतङ्गत्तसदं युवानं मृगन्न भीममुपहत्नमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्नेव बन्धु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तपरित्वेषस्य जन्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुष्वमेढ्भस्तोकायतनयाय मृडय मेढुष्टवशिवतवशिवो नः सुमना भव हरमे वृक्ष आयुधं निधाय कृत्यं वसान आचरति नाकं बिभ्रदागहे विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मिन्योपन्तुताः सहस्राणि सहस्रता बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृते सहस्रशो ये रुद्रा अधिभूम्याम् तेषां सहस्रयो जले वधन्वानि तन्मसे अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवा श्रीकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवा श्रीकण्ठादिपकं रुद्रा उपसृताः ये वृक्षेषु सुस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकासक्कपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु भूतोजनान् ये पथाम्पतिरक्षय ऐलभृता युञ्जितः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निषङ्गिणः ये एतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्थिरे सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषां वातो वर्षविषवस्तेभ्यो दश प्राचेद्दश दक्षिणा दश प्रतीचेद्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं जिष्मो यश्च नो विदम्बोजम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिबन्धनां मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नो यो अप्सु यवोषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै नमो अस्तु तमुस्तु हि सुषुस्सुधन्वायो विश्वस्य क्षयति भेषजस्य महे सौ ओ मनसाय रुद्रं नभो विद्येवसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमैतं वाशा मृत्यो मर्त्याय हन्तवे आन् यज्ञस्य मायया सर्वानवैजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवोम्।